श्री गणेश भगवान की जय। प्रेम से बोलिए श्री विष्णु भगवान की जय। बृहस्पतिवार के दिन भगवान विष्णु की पूजा करने का फल अनेकों गुना अधिक मिलता है। कहते हैं इस दिन विष्णु सहस्त्रनाम का पाठ करने से या सुनने से भगवान विष्णु की विशेष कृपा प्राप्त होती है। मान्यता है जो लोग अपनी इच्छा पूर्ण करवाना चाहते हों उन्हें बृहस्पतिवार के दिन पीले वस्त्र पहनकर पीले रंग के आसन पर बैठकर भगवान विष्णु का ध्यान करते हुए इस स्तोत्र का पाठ करना चाहिए। ओम श्री परमात्मने नमः। ओम नमो भगवते वासुदेवाय। अथ श्री विष्णु सहस्त्रनाम स्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते नमस्तमे विष्णुवे प्रभविष्णुवे। नमः समस्त भूतानां आदिभूताय भूभृते अनेक रूप रूपाय विष्णुवे प्रभविष्णुवे। वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तन्वं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् स्तुवन्तः कं कर्मर्चन्तः प्राप्नुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवता परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसार बन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषा सततोत्थितः। तमेव चार्चय नित्यं भक्त्या पुरुषं व्ययम् ध्यायानस्तुवन्नमस्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्य सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्माधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तुवैरर्चन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो अव्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगाग्ने यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः शर्वः शिवः स्थाणुर्भूतादिनिर्धिर्व्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभूः शम्भुरादित्यः। पुष्कराक्षो महास्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभो अमर प्रभुः। विश्वकर्मा मनुस्त्रष्टा स्थिविष्टः स्थिविरो ध्रुवः। अग्राह्यः शाश्वता कृष्णो लोहिताक्षः प्रतर्दनाः। प्रभूतस्त्रिककुब्धां पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमाक्रमाः। अनुत्तमो दुराधर्षः कृतिज्ञा कृतिरात्मवान्। सुरेशः शरणं शर्म विश्वरीताः प्रजाभवः। अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शिनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युत। वृषाकपरिमेयत्मा सर्वयोगिविनिसृतः। वसुरसुम्नाः सत्यः समात्मा सम्मितः समाः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवाः। अमृतः शाश्वतः स्थाणुर्वरारोहो महातपाः। सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूश्च चतुर्दष्ट चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनि पुनर्वसुः। उपेन्द्रो वामनः प्रांशुर्मोघः शुचिरुर्जितः। अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्य वपुः श्रीमान् मेयात्मा महादृदृक्। महेशवासो महीभर्ता श्रीनिवासः सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दां पतिः। मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्याभासुत्पाः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक् सिंहः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणः शस्ता विश्रुतात्मा सुरार्यः। गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः। निमिषो निमिषः स्त्रीग्वी वाचस्पतिरुदारधीः। अग्रीर्गामिणीः श्रीमान्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृत्तः सम्प्रमर्दनः। अहः संवर्तिको बहिर्निलो धरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग्विभुः। सत्कर्ता सत्कृता साधुर्जह्नुर्नारायणो नरः। असंख्येयो अप्रमेयात्मा विशिष्टा शिष्टकृच्छुचिः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः। वृषाही वृषभो विष्णुपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपा शिपिविष्टः प्रकाशिनः। ओजस्तेजोद्युतिधरा प्रकाशात्मा प्रतापना। ऋद्धा स्पष्टाक्षरो मन्त्रश्चन्द्राशुर्भास्करद्युतिः। अमृतांशुद्भवो भानु शशिबिन्दुः सुरेश्वरा। औषधं जगतः सेतु सत्यधर्मपराक्रमः। भूतभव्य भवन्नाथः पवनः पावनोऽनलाः। कामः कामकृत्कान्ता कामः कामप्रदः प्रभुः। युगादिकृद्युगावर्तो नैकमायो महाशनः। अदृश्यो अव्यक्तरूपश्च सहस्रचिदनन्तजित्। इष्टो अविष्टा शिष्टेष्टा शिखण्डी नहुषो वृषः। क्रोधः क्रोधकृतिकर्ता विश्वबाहुर्महीधरः। अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः। अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः। स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवानाः। वासुदेयो बृहद्भानुरादिदेवा पुरन्दरः। अशोक स्तारणस्तारा शूरा शौर्यजनेश्वरा। अनुकूला शतावर्तः पद्मी पद्मनिभीक्षणा। पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत्। महिद्रऋद्धो बद्धात्मा माक्षो गरुणध्वजः। अतुलः शर्वो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवानस्मितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरासहेयः। महीधरो महाभागो वेगवानिमिताशन। उद्भवा क्षोभणो देवा श्रीगर्भा परमेश्वराः। करणं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थाना संस्थाना स्थान्दो ध्रुवाः। परिधि परम स्पष्ट स्तुष्ट पुष्टः शुभीक्षणः। रामो विरामो विरजो मार्गो नेयोन्यः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमाः। वैकुण्ठपुरुषा प्राणा प्राणदा प्रणा पृथु। हिरण्यगर्भा शत्रुघ्नो व्याप्तो वायुरुधोक्षजाः। ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणाः। विस्तारः स्थावरस्थाणु प्रमाणं बीजं व्ययम्। अर्थोऽनर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णः स्थविष्टो अभूर्धर्मयुपो महामखः। नक्षत्रनेमिर्नक्षत्री क्षमा क्षामा समीहनः। यज्ञ इज्यो महेजस्य कृतुः सत्रं सतां गतिः। यज्ञ इज्यो महेजस्य कृतुः सत्रं सतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुवृतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। मनोहरो जित्क्रोधो वीरबाहुर्विदारिणः। स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भो धनीश्वरः। धर्मगुप्धर्मकृद्धर्मी सदत्सक्तक्षरमक्षरम्। अविज्ञाता सहस्रां शुचिर्विधाता कृतलक्षणाः। गभस्तनेमिः सत्तस्तः सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृतगुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमुपो अमृतपा सोमः पुरजित्पुरुषोत्तमः। विनिजयः सत्यसन्धो दाशार्हः सततां पतिः। जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः। अम्भोनिधिरनन्ता मा महोदधिशयोऽन्तकाः। अजो महारहः स्वभाव्यो जितामित्रः प्रमोदनाः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमाः। महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः। त्रिविध स्त्रीदशाध्यक्षो महाशृङ्गः कृतान्तिकृत्। महावराहो गोविन्दा सुषेणः कनकाङ्गदी। गुह्यो गभीरो गहनो गुप्तश्च गदाधरः। वेदा स्वाङ्गोजिता कृष्णो दृढा सङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामना। भगवान् भगहानन्दी वनमाली हलायुधा। आदित्यो ज्योतिरादित्या सहिष्णुर्गतिसत्तमः। सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदाः। दिविस्पृक् सर्वदृग्व्यासो व्याचस्पतिर्यो निजः। त्रिसामा सामगः सामनिर्वाणं भेषजं विषक्। सन्न्यासकृत्स्यः शान्तो निष्ठा शान्तिः परायणम्। शुभाङ्गः शान्तिदः सृष्टा कुमुदः कुवलेश्याः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियाः। अनिवर्ति निवृत्तामा संक्षिप्ता क्षेमकृच्छिवाः। श्रीवत्सवक्षाः श्रीवासः श्रीपति श्रीमतां वरः। श्रीदः श्रीशः श्रीनिवासः श्रीनिधि श्रीविभावनः। श्रीधरा श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयाः। स्वक्षः स्वङ्गः शतानन्दो नन्दिज्योतिर्गणेश्वरः। विदितात्मा विधीयात्मा सत्कीर्तिश्चिन्न संशयाः। उदीर्णः सर्वतश्चक्षुर्नीशः शाश्वत स्थिरः। भूषयो भूषणो भूतिर्विशोकः शोकनाशनः। अर्चिष्माञ्चिता कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो अप्रतिरथ प्रद्युम्नो अमितविक्रमः। कालनेमिनिः वीरः शौर्यः शूरजनीश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशः हरिः। कामदेवः कामपालः कामी कान्तः कृतागमः। अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः। ब्रह्मविद् ब्रह्माणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्म महातेजा महोरगाः। महाकृतुर्महायज्वा महायज्ञो महाविः। स्तव्या स्तवप्रिया स्तोत्रं स्तुति स्तोतारणप्रियाः। पूर्णः पूर्यता पुण्यः पुण्यकीर्तिर्नामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदा। वसुप्रदो वासुदेवो वसुर्सुमनाहवी। सद्गतिः सत्कृतिः सत्ता सम्भूतिः सत्परायणः। शूरसेनो यदुश्रेष्ठा सन्निवासः सुयामुनः। भूतावासो वासुदेवा सर्वासुनैलियोऽनलाः। दर्पदो दृप्तो दुर्धरो अथा पराजिताः। विश्वमूर्तिर्महादमूर्तिर्दीप्तिर्मूर्तिर्मूर्तिमान्। अनेकमूर्तिर्व्यक्तः शतमूर्तिः शताननः। एको नः का सवः कः किं यत्पदमनुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्च नन्दनाङ्गदी। वीरहा विषमा शून्यो घृताशीरचलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकर्धिक्। सुमेधा मेधजो धन्या सत्यमेधाधराधर। तेजोरुषो श्रुतिधरा सर्वशस्त्रभृतां वरः। प्रग्रहो निग्रहो व्यग्रो नैकशङ्खो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदविधिकपात्। समावर्तो अनिवृत्तात्मा दुर्जयो दुर्तिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः। शुभांगो लोकसारंगा सुतन्तुस्तन्तुवर्धना। इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमा। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनाः। अर्को वाजसनः शृङ्गी जयन्ता सर्वविजयी। सुवर्णबिन्दुरक्षोभ्या सर्ववागी सुरेश्वरः। महाद्यो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दुरः कुन्दः पर्जन्यः पावनोऽनिलः। अमृताशो अमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुवृता सिद्धः शत्रुजिच्छत्रुताः पुनः। न्यग्रोधो दुम्बुरो अश्वत्थश्चाणूरान्ध्ररिषूदनः। सहस्रार्चिः सप्तजिह्वा सप्तैधा सप्तवाहना। अमूर्तिनर्गो अचिन्त्यो भयकृद्भयनाशनः। अणुर्बृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान्। अधरस्वधृतः स्वास्या प्राग्वंशो वंश्यवर्धनः। भारभृत्कथितो योगी योगीशा सर्वकामुदः। आश्रमा श्रमणा क्षामा सुपर्णो वायुवाहना। धनुर्धरो धनुर्वेदो दण्डो दम्यता दमः। अपराजिता सर्वसहो नियन्तनामियोमयः। सत्यवान् सात्विकः सत्यः सत्यधर्मपरायणः। अभिप्रायः प्रियार्होरहः प्रियकृतप्रीतिवर्धनः। विहाय सगतिर्ज्योतिः सुरुचिर्हुतभृगिविभुः। रविर्विरोचना सूर्यः सविता रविलोचना। अनन्तो हुतभुग्भोक्ता सुखदो नैकदो अग्रजाः। अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। सनात् सनातनतमः कपिलः कपिर्भ्यः। स्वस्तिदः स्वस्ति कृतस्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्री विक्रमयुर्जितशासनः। शब्दादिकशब्दसः शिशिरः शर्वरीकरः। अक्रूरा पेशलो दक्षो दक्षिणः क्षमिणां वरः। विद्युत्तमो वीतभया पूर्णश्रवणकीर्तिनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्नाशनः। वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपो अनन्तशीर्जितमन्युर्भयापयः। चतुर्स्त्रो गभीरात्मा विदिशो व्यादिशो दिशिः। अनादिर्भुभुवो लक्ष्मी सुवीरो रुचिराङ्गदा। जननी जन जन्मादिर्भीमो भीमपराक्रमः। आधारनिलयो धाता पुष्पहासः प्रजाग्रः। ऊर्ध्वगा सत्पथाचारः प्राणदः भ्रमणाः पणः। ऊर्ध्वगाः सत्पथाचारः प्राणदः प्रणवः पणः। प्रमाणं प्राणनिलया प्राणभृत्प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजराधिकः। भूर्भुवः स्वस्थतरुस्तारा सविता प्रपितामहः। यज्ञो यज्ञोपतिर्यज्वा यज्ञाङ्गो यज्ञवाहिनः। यज्ञवृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः। यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नाद एव च। आत्मयोनिः स्वयं जातो वैकानासामगायनः। देवकीनन्दना सृष्टा क्षितीक्षः पापनाशनः। शङ्खखभनृद्दिकी चक्री शारङ्गधन्वागदाधरः। रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधाः। ॐ नम इति। वनमाली गदी शारङ्गी शङ्खी चक्री च नन्दिकी। श्रीमान् नारायणो विष्णुः वासुदेवो अभिरक्षतु। श्री विष्णु भगवान की जय।